रक्षेद पादतुलमस्तकम् इमं मन्त्रं समुच्चार्यं धारयेद्वामके भुजे कंठे वा धारयेदस्तु स वै देवो महेश्वरः तं दृष्ट्या देवता सर्वा प्रणमन्ति सुदूरतः तस्य तेजः प्रभावेन सम्यक् गन्तुं न शक्यते इंद्रादीनां लभेत् सत्यं भूपतिर्वशगो भवेत् वाक्सिद्धिर्ध्यायते तस्य अनिमा दृष्टिसिद्धयः आज्ञत्वा कवचं देव्याः श्यामलां यो जपेन्निरः तस्यावश्यं तु सा देवी योगिनी भक्षयेत्तुनं यः लोके सदा दुःखः हतो दुःखी भविष्यति जन्मकोटि सदा मुको मंत्रसिद्धिर्म विद्यते गुरुपादौ न मृत्स्कन्त यथा मंत्रं भवेत् श्रुतिः तदा तु कवचं देव्या सुफलं गुरुसेवया यः लोके नृपो भूत्वा पठेन्मुक्तो भविष्यति बोधयेत् परशिष्य